धातमं हरिः ॐ हरिः ॐ ऋषयत्वोर्जयत्वा भारवस्थो पाजवस्तदेवोपसभिता प्रार्पयतु श्रेष्ठतमजगर्मणे हरिः ॐ हरिः ॐ अग्नाराघि भीतरे ज्ञानो हव्यदाधरे निहोता सत्यवरीषि हरिः ॐ हरिः ॐ नो देवीरविष्टरापो भवन्तु भीतरे संयोरविश्वबन्धनाः हरिः ॐ हरिः ॐ भूमिचक्रे व्याहरेत् नमैतपस्यात् नारायणादेत्युवरिष्टात् भूमित्येकाक्षरं नम इति द्वे अक्षरे नारायणादेत् पञ्च अक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं मनमध्येति अनपप्रव सर्वमाजुनेति विन्दते प्राजापत्यं राजस्पोषं गौपत्यं ततो मृतत्वमस्तुते ततोऽमृतत्वमस्तुतदिति रेमं वेद इत्युपनिषत् अतगन्नाचाराद्यानगृह्यन्त उदकेन पूर्वपक्षाः पुण्याघेषकार्याणि यज्ञोपवीतना अप्रदक्षिणं च मोहि महाभागं रघुवीरं महाबलं द्वितीरमहतारां भ्रामं छत्रावृतामनं सन्दृष्ट्वा शत्रुं तारं महर्षीणां सुखापघं भूभृष्टा वैदेही वर्तारं वृषस्वरे सर्वलोकशरण्याद राघवादमहात्मने निवेदतु मां क्षिप्रं विभीषणमुपस्थितं तासामाभिरवोचवरस्परमानमुकाम्बुजः पीताम्बरधरसग्वी साक्षान् मन्मथमन्मतः वैकुण्ठे परे लोके श्रिया सार्धं जगत्पतीः हस्ते विट्टलचं ध्यात्वा भक्तैर्भागवतैः सह ज्योतिं च विट्टलभवरान् विट्टर्भनान् विट्टर्गिरज्योतिषस्य नद्यः समुद्राश्च सरीभ सर्वं यदस्ति यन्नास्ति हि विप्रवर्ह्या माध्यापि परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामि पुष्करणीतीरे रमजा सह मोदते वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समो देव न भूत न भविष्यति नमस्तस्मै वराहाज लीलजोद्धरते महीं पुरमध्यगतोरश्च मेरुकणकणाधते फाल्गुणे मासि पूर्णायामुत्तरक्षं दुवासरे गोविन्दराज भगवान् प्रातुरासीन्महामुने पद्मा पद्मसरो मध्ये प्रसन्नवदने क्षणा प्रातुरासी जगन्नाथं पश्यन्ति प्रियदर्शना बोधिरादगिरिं गत्वा स्वामि पुष्करणी तटे रमते रमणीकान्ते रमणीये श्रियपतिः சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் பின்னால் வரவடியாம் நீல் கடலுள் என்னும் புனையாம் அணிவிளக்காம் பூம்பட்டாம் புல்குமணையாம் திருமார்கரவு சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் பின்னால் மறவடியாம் நீல் கடலுள் என்னும் புனையாம் அணிவிளக்காம் பூம்பட்டாம் புல்குமணையாம் திருமார்கரவுங்கரதாங்கல்பகத்வராரவிந்தாங்குசபத்ரலாம் त्रिविक्रमत्वचरणाम्बुदध्वरमदीयमूर्धानमलङ्करिष्यति ॐ अखिलभुवनजन्मस्ते मङ्गादलीले विनसति भीतभूतवराधरक्षेयदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिभासे भवतु मम परस्मिन् शमुषी भक्तिरूप हरित्राणाय साधूनां विनाशाय चतुष्कृताम् धर्म संस्थापनार्तार सम्भवामि युगे युगे श्रीमाधवाङ्ग्रिदलतद्वध नित्यसेवा प्रेमाविलासदपदाङ्गुसपादभक्तं कामादितोदगरमात्मपदाश्रितानां रामानुजं यतिपतिं प्रणमामि मूर्धनां शरणमुपगतानां मानवानां सुराणाम् अभयवरदमीशं सच्चिदानन्दरूपं दिनकरशतकोटिप्रख्यकोटिररत्नं दितिललितपदाब्जं भावजे श्रीनिवासम् आदिदेवजगन्नाथपुराणपुरुषोत्तमा अनन्तदेवदेवेशा नमस्ते गरुडध्वजा श्रीनगर्यां महापुर्यां ताम्रपर्ण्युत्तरे तटे तिन्त्रिणीमूलधाम्ने श्रीशतकोपादमङ्गलम् विश्वादादिवेङ्कटेशवरद श्रीमन्दजावारिधे स्वामिन्नद्दुतचर्यवाकपमिदं पञ्चाङ्गमाकन्यतां सौमुख्याद्भवदीयसन्निधिभवं यशृण्वतां देहिनाम् आरोग्यादि ममोघसम्पद्वदरे कुर्वन्ति सर्वे ग्रहाः अद्योदय शरदमार्ताण्डमण्डलोदरादि स्वस्थ स्त्री चान्द्रमाणेन श्रीहेवलम्बिनाम संवत्सरः दक्षिणाजनम् हेमन्तऋतुः मार्गशीरमासः आङ्ग्लसंवत्सरम् 2017 नेडु
నవంబర్ నెల 21వ తేదీ కార్తీక నెల 5వ తేదీ మంగళవారము తదీయ 32 52 మూల నక్షత్రం 49 35 ధృతి నామయోగము 41 5 తైతుల కరణము 5 12 భోగ్యం 4 43 రేపటి దినం నవంబర్ నెల 22వ తేదీ కార్తీక నెల 6వ తేదీ బుధవారము చవితి 43 10 పూర్వాషాఢ నక్షత్రం 56 పూజ్యం శూలం నామయోగము 42 20 వణదికరణము 10 30 తిరుచానూర్ శ్రీ పద్మావతి తాయార్ల రథోత్సవం భోగ్యం 4 32 పునఃశ్రవణము నేడు నవంబర్ నెల 21వ తేదీ కార్తీక నెల 5వ తేదీ మంగళవారము తదీయ మూల నక్షత్రం ధృతి నామయోగం తైతుల కరణం భోగ్యం 4 43 కాలే వర్షదు వర్జన్యక పృథివీ సస్యశాలిని దేశాయం క్షోభరహితో బ్రాహ్మణ సంతు నిర్భరాః స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిమహీసాః గుహబ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకా సమస్త సుఖినో భవంతు. శ్రీవారి యాదాస్తు తిరుమల తిరుపతి దేవస్థానం జమచెట్ట 20/11/2017 సంవత్సరం సోమవారం ఉదయం కొబ్బరి కానుక